अभिरञ्जत सुरेश्वरं प्रोवाच विनयात् भीमान् ऋषीणां वाक्यमुत्तमम् व्याधयो हि समुत्पन्ना सर्वप्राणिभयङ्कराः तद्ब्रूहि मे शमोपायं यथावत् अमरप्रभो तस्मै प्रोवाच भगवान् आयुर्वेदं शतक्रतुः पदैरल्पमतैर्बुद्ध्वा विपुलं परमर्शये हेतुलिङ्गौषधज्ञानं स्वस्थापूरपरायणं त्रिसूत्रं शाश्वतं पुण्यं बहुदेयं पितामह सो अनन्तपालं त्रिस्कन्दम् आयुर्वेदं महामतिः यथावत् कचिरात् सर्वे बुबुधे तन्मना मुनिः ते आयुरमितं लेभे भरद्वाजसुखान्वितं ऋषिभ्यो नाधिकं तच्च शशंसानवशेषयन् ऋषयश्च भरद्वाजात् जुगृहसम्प्रजाहितं दीर्घमायुश्चिकित्सन्तो वेदवर्धनमायुषः महर्षयस्ते तदृशुर् यथावत् ज्ञानचक्षुषा सामान्यं च विशेषं च गुणान् द्रव्याणि कर्म च समवायं च तज्ज्ञात्वा तत्रोक्तं विधिमास्थिताः लेखिरे परमं शर्म जीवितं चाप्यनित्वरम् अथ मैत्री परपुण्यम् आयुर्वेदं प्रसर्वसुः शिष्येभ्यो दत्तवान् षड्भ्य सर्वभूतान् कंपया अग्निवेशश्च भेलश्च जतुकर्णः पराशरः हारितक्षारपाणिश्च जगृहुत्सुर्मुनेर्वचः बुद्धिर्विशेषस्तत्रासीत् नोपदेशान्तरं मुनेः तन्त्रस्य कर्ता प्रथमो अग्नियेशो यतो भवत् अत भेलादयश्चक्रो स्वं स्वं तन्त्रं कृतानि च श्रावयाम् आसुरात्रेयं सरसङ्घं सुमेधसः श्रुत्वा सूत्रणमर्थानां ऋषयः पुण्यकर्मणां यथावत् सूत्रमिति दृष्टे भूमेरिरे सर्वम् एवं स्तुवंस्तांश्च सर्वभूतहितेशिनैः साधुभूतेषु न क्रोश इत्युच्चै अब्रुवन् समम् तं पुण्यं शुश्रुवः शब्दं दिवि देवर्षयः स्थिताः सामरः परम